गङ्गाधामेश्वरी दासीभूत समस्तदेव वनितां लोकैकदीपाङ्कुराम् मन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधरा त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा कुशो भाषमभीतिमुद्राङ्करैर्वहन्तीं कमलासनस्था कोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं मङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मीः प्रचोदयात् वामं वाममद्य सवितः सवितरद्य वामं वाममद्य सवितः सवितरद्याद्य सवितर्वामं वामगो सवितरद्याद्य सवितर्वामं सवितर्वामं वामगो सवितः सवितर्वाममुगो वामगो सवितः सवितर्वाममो वाममुगो वामं वाममुष्वश्व उवामं वाममुष्वः उभुष्वो दिवे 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 दिवेश्व उभुष्वो दिवे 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 दिवेश्वश्व दिवे दिवे वामं वामं दिवे दिवेश्वश्व दिवे दिवे वामं दिवे दिवे वामं वामं दिवे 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 वाममस्मभ्यमस्मभ्यं वामं दिवे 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 वाममस्मभ्यम् दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यं वामं वाममस्मभ्यगुं सावीरस्मभ्यं वामं वाममस्मभ्यगुं सावीः अस्मभ्यगुं सावीरस्मभ्यमस्मभ्यगुं सावीः अस्मभ्यमित्यस्माभ्यम् सावीरिति सावीः वामस्य वामस्य हि क्षयस्य हि वामस्य वामस्य हि क्षयस्य क्षयस्य हि क्षयस्य देव देव क्षयस्य हि क्षयस्य देव क्षयस्य क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य क्षयस्य देव भूरे विममे विममे पार्थिवानि पार्थिवानि विममे रजागुंसि रजागुंसि विममे पार्थिवानि पार्थिवानि विममे रजागुंसि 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 विममे विममे रजागुंसि यो यो रजागुंसि विममे विममे रजागुंसि यः मम इति विममे रजागुंसि यो यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायद यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदुत्तरगो सधस्थम् सधस्थमुत्तरमुत्तरमुत्तरगुं सधस्थं विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः उत्तरमित्युत्तरम्
सधस्थम् विचक्रमाणो विचक्रमाणः सधस्थगुम् सधस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणः सधस्थगुम् सधस्थम् विचक्रमाणस्त्रेधा सधस्थमिति सधास्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगाय स्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगाय स्त्रेधा त्रेधोरुगायो विष्णोर्विष्णोरुगाय स्त्रेधा त्रेधोरुगायो विष्णोः उरुगायो विष्णोर्विष्णोरुगाय उरुगायो विष्णोरराटगोरराटम् विष्णोरुगाय उरुगायो विष्णोरराटम् उरुगाय इत्युरुगायः रराटगोरराटम् विष्णोर्विष्णोरराटमस्य शिरराटम् विष्णोर्विष्णोरराटमसि रराटमस्य शिरराटगुम् रराटमसि विष्णोर्विष्णोरसि रराटगुम् रराटमसि विष्णोः विष्णोर्विष्णोरस्य सि विष्णो पृष्ठम् पृष्ठम् विष्णोरस्य सि विष्णो पृष्ठम् विष्णो पृष्ठम् पृष्ठम् विष्णोर्विष्णो पृष्ठमस्य सि पृष्ठम् विष्णो पृष्ठमसि पृष्ठमस्य सि पृष्ठम् पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठम् पृष्ठमसि विष्णो विष्णोर्विष्णोरस्य सि विष्णोष्ण्यत्रे विष्णोरस्य सि विष्णोष्ण्यत्रे